नमस्ते। संभाषण संस्कृतं वार्तावाहिनी संस्कृत कार्यक्रमाय स्वागतं व्याहरामि। मित्राणि, अस्माकं सौभाग्यवशात् अत्र अस्माकं पार्श्वे वर्तन्ते श्रीमन्तः वेदान्तं कुमारस्वामी महोदयाः। एते महानुभावाः बहूनां तत्र ग्रन्थरचयितारः वर्तते। बहुकालं यावत् संस्कृत आचार्यरूपेण कार्यं कृत्वा निवृत्तः अभवत्। पूर्णरूपेण संस्कृतभाषा हिताय, लोकहिताय, हैन्दव समाजस्य हिताय, हैन्दव जनानाम् उद्धरणाय च सर्वदा निरन्तरं चिन्तयन्तः सन्ति। संस्कृत संभाषणस्य प्रचारः भवतु, प्रसारः भवतु, सर्वदा अपि जनाः संस्कृतेन सम्यक् भाषणं कुर्वन्तु इत्यपि महोदयः सर्वदापि किं वदामः चिन्तयति। तादृशः महानुभावः अस्माकं स्टुडियो तत्र आगतवान् आसीत्। इदानीं महोदयस्य वयं साक्षात्कारं स्वीकुर्मः। महोदय, भवद्भिः इदानीं कृतानि, क्रियमाणानि, करिष्यमाणानि कार्याणि अस्माकं प्रेक्षकजनान् सूचयन्तु, वदन्तु इति अहं प्रार्थयामि। तथास्तु। चतुर्मुखमुखाम्भोजवनहं सवधोर्मम मानसे रमतां नित्यं सर्वशुक्ला सरस्वती। मम प्रियमित्रस्य डॉक्टर राजेन्द्र प्रसादस्य हस्ते दातुं केचन लेखाः मया आनीताः। तत्र प्रथमः तावत् देशभक्तिः दैवभक्तिः इति। अधुना अयं क्लेशः भवति, यत्र देशभक्तिः भवति तत्र दैवभक्तिः नास्ति। यदा हिन्दूसमाजे दैवभक्तिः वर्धते तत्र देशभक्तिः नामापि न गृह्णन्ति। अयं महान् क्लेशः। अस्य क्लेशस्य परिहाराय कः उपायः करणीयः इति मया चिन्तनं कृतं। तद्विषये च निबन्धः रचितः, स च DTP कारितः। ततः परम् एतादृशानां लेखानां विशेषाणां च प्रचाराय आयुष्मान् राजेन्द्रप्रसादः अस्माकं साहाय्यं करिष्यति इति बुद्ध्या अहमत्र एतान् आनीतवान्। ततः परम् अत्र अस्ति सत्यव्रतकथा विशेषमुलु। सत्यनारायणस्य व्रतसमये पञ्चकथाः श्रूयन्ते। तासां कथानां मन्त्रार्थः कः भवति इति मया बहोः कालात् पूर्वं पुस्तिकाः मुद्रापिताः। तासां पुस्तिकानां व्ययः सञ्जातः। सुहृदां हस्तेषु सर्वाणि पुस्तकानि दत्तानि, अतः एकम् अवशिष्टं। तस्य जेराक्स् कापि कृत्वा केवलम् अस्य कृते अद्य आनीतवान्। तदपि भवन्तः एतद्वारा श्रोतुमर्हन्ति। यतोहि एते अमूल्याः ग्रन्थाः श्रोतॄणां जिज्ञासूनां कृते बहु उपयोगकराः भवन्ति। किन्तु यदा अस्मादृशाः तेषां व्याख्यानं कुर्वन्ति तदैव विषयः विशदः भवति। तस्मात् हेतोः अस्माकं प्रचारसमये कश्चन मुख्यः विषयः अस्ति। एवं बद्धकरः नैव स्यात्। अस्माकं पूर्वपुरुषैः महान् अत्याचारः कृतः। वयं यस्मात् हेतोः दासानुदासाः भवामः। केवलं गुरूणाम् उक्तं वचनं पालयितुमेव प्रभवामः, कस्मादिति वक्तुं नैव प्रभवामः। इयं महती हानिः। अस्माकं पूर्वपुरुषाणां ईदृशाः उपदेशाः सन्ति, आसन्, भविष्यन्ति च। यतो त्वं स्वस्य कर्तव्यं पालय। रैट्स्, ड्यूटीस्। स्वस्य कृते कः अधिकारः अस्ति, कस्मिन् वयम् अधिकृताः स्मः, अस्माकं स्वकीयं किमस्ति, तस्य पालनं रक्षणं वयं कुर्मो वा न वा इति चिन्तैव नास्ति। ईदृशं पालनं पोषणं च अस्माकं पूर्वपुरुषैः कृतं। तस्मात् कारणं कुत्र अस्ति? अस्मासु एव तिष्ठति। अयं नवीनः विषयः मया आविष्कृतः। तस्मात् हेतोः अधुना भूयान् प्रचारः मया क्रियते। यदा कश्चित् बद्धकरः तिष्ठति तस्य बुद्धौ
ఉపక్రమం కర్తుం శక్తి న భవతి. మిర్రర్ నామికాయాం ఆంగ్లపత్రికాయాం అయం విషయः ప్రస్తుతः. अपि च पिठापुरनगरे श्रीपादवल्लभः महोदयाः एवमेव उपविशन्ति. विवेकानन्दः अपि एवमेव करोति. तस्मात् अस्माभिः तेषाम् अनुसरणं नैव करणीयं. कुतः? पुराणमित्येव न साधु सर्वं न चापि काव्यं नवमित्यवद्यम्. अस्मिन् विषये पुराणकमित्येव न साधु धर्मस्मिन् विषये कालिदासादीनां महापुरुषाणां रचनासु उपदेशेषु च बहवः दोषाः सन्ति इति विज्ञाय मया निबन्धः रचितः. स्वयं निबन्धः राष्ट्रीयसंस्कृतसंस्था. अनेन किं सञ्जातम्? उदाहरणार्थं पञ्चाङ्गे लिख्यते 96 श्राद्धानि करणीयानि. कर्तुं शक्यते वा? यदि कर्तुं न शक्यते तैः कथं लिखितं? तेन किं सञ्जातम् अधुना? अस्माभिः अपराधिभावना अनुभूयते. पुण्यानि कर्माणि यावन्ति सन्ति प्रतिदिनं बहूनि लिखितानि पञ्चाङ्गेषु. अस्माभिः कर्तुं शक्यते वा? न. पूर्वपुरुषवत् वयं पुण्यजनाः न भवामः, पवित्राः न भवामः इति चिन्ताग्रस्ताः भवामः. इयं मूर्खता एव. तस्मिन् काले वयं न निवसामः, अस्मिन् काले ते नैव सन्ति. तस्मादेव हेतोः त्रीन् महापुरुषान् वयं सन्ततं स्मरामः. एकः अस्ति पुराणमित्येव न साधुधर्मः इति कालिदासेन उक्तम्. द्वितीयः अस्ति विवेकानन्दः. ये अब्राह्मणाः सन्ति ते अवश्यं संस्कृतं पठेयुः, साधु शिक्षेरन्, अन्यानपि अध्यापयेयुः. ब्राह्मणैः सह स्पर्धया सर्वान् संस्कारान् ते वहेयुः, सर्वाणि पुराणानि पठेयुः. तदा किं च सञ्जातं? भारतदेशस्य सौभाग्यं वर्धते. तत्तु नैव सञ्जातम्. अतो हेतोः भीतिं विना अहं प्रकटनं करोमि. अद्यत्वे स्मार्तकर्माणि कारयन्ति ये मूर्खाः ब्राह्मणाः, ते बहूनि स्खलितानि कुर्वन्ति जानन्तः अजानन्तश्च. यदि अपोजिशन् पार्टी अस्ति, प्रतिपक्षाः सन्ति, तर्हि तथा नैव स्यात्. ब्राह्मणाः विदित्वा अविदित्वा संस्कृतभाषां केवलं ग्रन्थालयभाषाम् अकुर्वन् अत्र सन्देहः नास्ति. तस्मात् हेतोः किं सञ्जातं? स्वातन्त्र्यसमयेपि यः गान्धीमहात्मा आसीत् सः गोमतिः नाम कोमटिः, सोऽपि भीतः स्वयं स्पष्टमलिखत्, मुसल्मान् महोदयानां साह्यं विना वयं बलहीनाः स्मः, तस्मात् हेतोः तेषां साह्यं विना वयं जीवितुं न पारयामः इति. इदानीं तरुणाः किं कुर्युः महोदय? इदानीं 1 लक्षजनाः संस्कृतं पठन्ति पाठशाला कलाशालायां. ब्रवीमि. तस्मात् हेतोः ये पूर्वपुरुषाः गान्धीमहात्मसदृशाः आसन्, तेपि अस्माकं दुर्भाग्यवशात् सम्यक् निर्देष्टारः नासन्. तेषां वचनानपि मानयित्वा वयं मूर्खाः भवामः. एतेषां विशेषाः अस्मिन् लेखे विस्तृतरूपेण रचिताः. तस्मात् हेतोः सङ्ग्रहेण यत्किञ्चित् उक्त्वा पुनः परस्तात् सम्मेलनम् अस्माकं भविष्यति इति मत्वा वयं सङ्ग्रहेणैव कतिचन विषयान् प्रस्तोतुमिच्छामः. अत्र भीतिः या अस्ति, तस्याः साहाय्येन भेदोपायः सञ्जायते. भेदोपायेन ब्रिटिश् जनाः अस्मान् अवञ्चयन्. एवञ्च कथं भीतिः अस्माकं शरीरे, अस्थिषु, रक्तप्रसारे च चिरजीर्णा भवति इत्येते विषयाः 12 विधाभिः अत्र मया उल्लेखिताः. इमञ्च निबन्धम् अस्मत्प्रियसुहृदास्ते ददामि. अधुना मम प्रियसुहृदा किमुक्तं? पाठनविषये च के दोषाः सन्ति, तत्र दोषिणः के? संस्कृतपाठनविषये कथं जनाः असमर्थाः भवन्ति इति उचितं प्रश्नम् अपृच्छत्. अत्र प्रथमं कारणं विद्यालयेषु
कलाशालासु अन्यत्र च संस्कृतस्य आरम्भः प्राथमिककक्षायां नैव भवति। यत्र च प्राथमिककक्षायां नैव भवति तत्र भूमिका नैव सिद्ध्यति। यदा निःश्रेणिकां विना उपरि उपरि गन्तुं नैव शक्नुमः, तथा सोपानसरणं विना उपरि उपरि नैव गन्तुं शक्नुमः, तथा प्राथमिककक्षायां मध्यमकक्षायां इंटर्मीडियेट् कक्षायां BA कुत्रापि संस्कृतं नास्ति, यत्रापि अस्ति द्वित्राणि अन्तराणि दीयन्ते, पीरियड्स् दीयन्ते। तेन असन्तुष्टाः जनाः हाफ् नालेड्ज् इस् डेञ्जरस् इत्यस्य उदाहरणं भवन्तः असमर्थाः भवन्ति। ये असमर्थाः भवन्ति ते एव पाठयन्ति। वारं वारम् इदमेव उदाहरणं मया दीयते। यथा प्राथमिककक्षासु पञ्चकक्षाः सन्ति। पञ्चमकक्षायां यः उत्तीर्णः छात्रः सः पञ्चमकक्षां पाठयितुं शक्नोति वा, तस्य नियुक्तिः भवितुमर्हति वा? संस्कृतशिक्षणशिबिरे ये सुशिक्षिताः सन्ति, मासेन मासद्वयेन वा ये लघु यत्किञ्चित् जानन्ति ते एव गत्वा अग्रे पाठयन्ति, तत्रापि दोषाः भवन्ति। एतेन किं प्रयोजनं? तस्य एकमेव शृणं वाल्मीकिरामायणस्य पारायणं। प्रतिदिनम् एकः सर्गः अवश्यं पठनीयः। तेन महान् उपयोगः भवति। संस्कृतभाषा युष्मान् अनुधावति। वयं जानीमः, वाराणस्यां मया निवासः कृतः। तत्र कश्चित् सज्जनः शङ्करभाष्यं वारं वारं पठितवान्। अज्ञः, संस्कृतं न किञ्चित् जानाति। एवमेव कश्चित् न केचित् रामायणस्य पारायणं कुर्वन्तः संस्कृतज्ञाः अभूवन्। तेषां मध्ये कश्चित् त्यागराजचरित्रं संस्कृतभाषायाम् अरचयत्। अयं महिमास्ति रामायणस्यादि केऽपि न ब्रुवन्ति। टीवी मध्ये महान्तः विद्वांसः आयान्ति, नैव प्रकटयन्ति। अस्मात् कारणात् मया सुष्ठु प्रकटनं कृतं। ये अस्मादृशाः पंडिताः सन्ति ते बहुभिः अनुवादैः लोकान् वञ्चयन्ति, प्रतारयन्ति। उदाहरणार्थम् अनेकशतसहस्रव्याख्याः सन्ति, अनुवादाः सन्ति गीतायाः विषये। तत्र सुन्दरचैतन्यानन्दः अस्ति, काळहस्तिस्वामिनः सन्ति, राधाकृष्णस्य अन्यः अस्ति, बहवः सन्ति। मतभेदाः सन्ति एव। कस्य मतमनुसृत्य वयं गीताम् अवगाढुं शक्नुमः? प्रश्नः तदवस्था एव। तस्मात् हेतोः यावन्तः पंडिताः अग्रे चलन्ति व्याख्यानैः अनुवादैश्च, ते सर्वे शत्रवः, समाजशत्रवः। इदं रहस्यम्। अस्मान् पंडितानेव वयं निन्दितुं प्रवृत्ताः स्मः। यथार्थवादी बन्धुविरोधी। तस्मात् किं वक्तव्यं? तृतीयः महान् पुरुषः, प्रथमः कालिदासः, द्वितीयः विवेकानन्दः, तृतीयः नेहरूमहाशयः। नेहरूमहाशयः किमब्रवीत्? भारतीयजनाः वर्तमानकाले न जीवन्ति, पुरातनकाले एव जीवन्ति। ये मृतः तेषामेव सन्मानं कुर्वन्ति। यावत् जीवति, वर्तमानः भवति मनुष्यः, तस्य परिगणनं नैव भवति। सरिकालपुवाररुत्सरे एकदा। तस्मात् हेतोः जवाहरलाल् महोदयस्य वचनमपि मया वारं वारं स्मरेत्। यदि वर्तमानयुगे वयं वर्तामहे तर्हि आपस्तम्भसूत्रस्य अनुसारेण बस्तस्य अथवा अजस्य मांसं दातव्यं भोक्तॄणां पत्रेषु। तस्य पालनं कुर्मो वा? नैव कुर्मः। तर्हि के श्रेयांसः? वयमेव श्रेयांसः। यतोहि वयं मांसाहारं परित्यज्य अनेकशतसंवत्सराः व्यतीताः। अस्माकं पूर्वपुरुषाः नैव स्पृशन्। तस्मात् हेतोः बहूनां ऋषीणाम् अपेक्षया वयं श्रेयांसः इति वयं न जानीमः। वर्तमानयुगे वर्तमानाः नैव भवामः। तस्मात् हेतोः वयं वारं वारं पश्चात्तापं भवामः यत् षण्णवतिश्राद्धानि मया नानुष्ठितानि। कस्मात् यः लिखति पञ्चाङ्गे सः अनुष्ठितवान् वा? नागेशभट्टस्य वचनं सर्वैः स्वीकरणीयं शिरसि। केवलं भीतिजननेन
अयं सन्मार्गे प्रतिष्ठते इति मत्वा ते यत्किञ्चित् अलिखन् धर्मशास्त्रेषु सर्वेषां धर्मशास्त्राणां पालनं च नैव कर्तुं शक्नुमः, कोऽपि न शक्नोति। इदम् अविदित्वा सर्वदा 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 इन्फीरियारिटी काम्प्लेक्स्, न्यूनताभावेन वयं बलहीनाः भवामः। महती दुर्दशा। अस्याः विज्ञापनाय एव मया कटिबन्धः कृतः, बहु व्ययः क्रियते लेखनार्थं, पुनः DTP करणार्थं, जेराक्स् करणार्थं, मुद्रापणार्थं। यत्किञ्चित् चलति, यावत् अस्य जनस्य जीवितं ध्रियते तावत् यद् सत्यम् अस्माभिः गृहीतं तस्य अवश्यं प्रकटनं कुर्मः, करिष्यामश्च। मया च काचित् प्रणाली रचिता संस्कृतभाषण संस्कृतशिक्षणविषये च। तत्र किमिति यास्केन किमुक्तं, नामाख्यातोपसर्गनिपाताश्च इति 4 भाषाभागाः। तुलनातु व्याकरणं च मया रचितं, तस्य प्रख्यापनेन सुलभः मार्गः मया निर्मितः एव, किन्तु तस्य पाठनार्थं मम कृते अवकाशः एव न लभ्यते। किमहं मूर्खः भवामि अन्ये इति न जानीमः, किं कुर्मः। अतो हेतोः अपि च 4 भाषाभागाः कृत्तद्धितसमासाश्च। शब्दरूपाणां विस्तृतिः कथं भवति, कृदन्तरूपेण तद्धितान्तरूपेण समासरूपेण च। 4 भाषाभागाः 3 शब्दविशेषाः सङ्कलय्य 7 एव सन्ति। तस्मात् एकस्मिन् सप्ताहे वयम् एतान् विषयान् उद्दिश्य शिक्षणं दातुं प्रभवामः। अस्य विस्तृतरूपेण 14 दिनेषु, अपि च विस्तृतरूपेण 21 दिनेषु। तदा सौविध्यं भवति। अस्माकं प्रशिक्षणं यदस्ति तत् कम्पेरेटिव् स्टडी तुलनात्मकपद्धत्या चलति। तस्मात् हेतोः सर्वाः भाषाः अस्माकं करगताः सन्ति, 4। तस्य पुनर्मुद्रणं भवति। अद्यत्वे मम द्वितीयपुत्रः तद्विषये प्रयत्नं करोति, निमग्नः भवति। तुलनात्मकसरलसंस्कृतव्याकरणस्य 2वारं मुद्रणं चलति। इयं शुभसूचना। तस्मात् हेतोः अत्र दोषः कः, प्राथमिककक्षासु यथा आङ्ग्लभाषायाः यावन्ति अन्तराणि दीयन्ते तावन्ति अस्याः कृते अपि दातव्यानि इति निर्बन्धः करणीयः। तदर्थम् अस्माभिः कोलाहलः उत्थापनीयः। अपि च महान् खेदः जायते, संस्कृत एकाडेमी इत्यादिषु विश्वविद्यालयेषु अन्यत्र च वाल्मीकिजयन्ती नैव क्रियते, नैव परिपाल्यते, व्यासजयन्तीं नैव जानन्ति, कालिदासजयन्तीमपि विस्मरन्ति। अपि च आगामिनि 9 तारिकायाम् आगस्ट् मासे संस्कृतदिवसः भविष्यति। किन्तु सनातनधर्मविषये यः ग्रन्थः उद्ग्रन्थः रचितः षण्मुखं महोदयेन, तत्र रक्षाबन्धनविषये लिखति। अयं संस्कृतदिवसो महोत्सवस्य दिनं पवित्रः दिवसः इति स एव नैव लिखति। पण्डिताः अपि विस्मरन्ति। तस्यायं दोषः। वयं पब्लिसिटी प्रकाशनं कर्तुं नैव शक्नुमः। वी आर् वेरि मच् बिहैण्ड् इन् रेस्पेक्ट् आफ् मिशनरी जील् एण्ड् पब्लिसिटी। मिशनरी जील् नाम देवदूतवत् पूरेषां वचनानि गृहीत्वा अन्येषां समक्षं ये प्रस्तावनं कुर्वन्ति, बोधयन्ति, तेन उत्साहेन अग्रे चलन्ति क्रिश्चियन् महोदयाः। मित्रराइजम् इति कृत्वा भवान् जानात्येव, तत्र सूर्याराधना मात्रेण सर्वेषां हिन्दूजनानाम् ऐकमत्यं वर्धिष्यते इति मया लघुपुस्तिकाः मुद्रापिताः बहुवारं। 15,000 प्रतयः उत्तीर्णाः। पुनः करणीयम्। अन्ये महान्तः धनवन्तोपि अग्रे नायान्ति। अस्य देशस्य इयमेव महती दुर्गतिः। सर्वे जनाः जैसे चलता है चलने दो, हमारा क्या जाता है। सर्वः उदासीनः भवति। तेषां शरीरे जीवशक्तिः अस्ति वा न वा स्वयं न जानाति।
कस्मात् अस्माकं पूर्वपुरुषाः मूर्खाः आसन् तैः रचिताः ग्रन्थाः अपि मूर्खपद्धत्या रचिताः तेषां शिष्यप्रशिष्याश्च गङ्गिरेद्दुवत् बलियोर्दवत् चलन्ति महत् दुःखं जायते विश्व हिंदू परिषद जनाः किं कुर्वन्ति गणेशनिमज्जनमहोत्सवे महान् कोलाहलः अनावश्यकः सङ्गीतस्य नृत्यस्य गीतानां च महान् कोलाहलः अनावश्यकः अनुचितः क्रियते तस्य निर्बन्धः तस्य निरसनं निराकरणं कुतः न क्रियते विश्व हिंदू परिषद महोदय हिन्दुजनानां कृते सूर्यासनमेव शरणं तेन ऐकमत्यं भवति इति यत् यः निबन्धः मया रचितः सः विश्व हिन्दू परिषद पत्रिकायां प्रकाशितः पत्रिका मम समीपे नैव आयाति कश्चित् सुहृतो एतादृशः माम् उक्तवान् मया पठितः 12 वर्षेभ्यः प्राक् ईदृशी दुर्गतिः तस्य पठनेन बीजेपी जनाः विश्व हिंदू परिषद जनाः RSS जनाश्च अद्य यावत् उत्थाय कटिबद्धाः भूत्वा अस्य प्रचाराय अग्रे चलेयुः तादृशी परिस्थितिः अद्यापि नागता इति वयं खेदं वहामः तस्मात् हेतोः यथा यथा चिन्त्यते एकः प्रथमः उपायः प्रतिदिनं प्रत्येकं भारतीयः वाल्मीकिरामायणे एकं सर्गम् अवश्यं पठेत् द्वितीयः उपायः तुलनात्मकं सरलव्याकरणं यद् मया रचितं तस्य उपयोगः भवेत् मादृशरीत्या तत्र 7 विषयाः सन्ति मया चिन्तितं भागवतसप्ताहे प्रवचनानि मया कृतानि संस्कृतसप्ताहः कस्मात् नास्माभिः निरुह्यते 4 भाषाभागाः 3 शब्दरूपा विशेषाः कृतसमासाश्च एतेषां ज्ञानेन संस्कृतस्य भाषणं शिक्षणं सफलीकृतं भविष्यति इति आशावादिनः वयं भवामः आशिषः च दद्मः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण ब्राह्मणेभ्यः समस्तु लोकाः समस्ताः सुखिनो मित्राणि वयं दृष्टवन्तः महोदयस्य सर्वेदानपि भावान् सम्यक्तया सः संस्कृतेन प्रकटीकृतवान् आसीत् महोदयः अपि सर्वेपि भारतीयाः हिन्दवश्च संस्कृते सम्यक्तया सम्भाषणम् इति आकाङ्क्षते संस्कृतसम्भाषणम् आगच्छति तर्हि पूर्वं महोदयः स्वयम् उक्तवान् आसीत् वयं तेलुगुभाषया भाषामहे इति कारणेन तेलुगुसाहित्यम् अवगच्छामः एवं हिन्दीभाषया च बहवः जनाः एवं निरया भाषन्ते इति कारणेन हिन्दीसाहित्यं हिन्दीसङ्गीतं हिन्दीगीतानि च सम्यक्तया आस्वादयन्ति अनुभवन्ति च एवम् आङ्ग्लभाषा सम्भाषणम् आगच्छति तर्हि आङ्ग्लसम्भाषणमपि आङ्ग्लसाहित्यमपि सम्यक्तया अवगच्छन्ति एतादृशरूपेण महोदयः स्वयं पूर्वं प्रकटितवान् आसीत् यदि संस्कृतेन जनाः सम्भाषन्ते वदन्ति नित्यनिरन्तरं संस्कृतसम्भाषणेपि तत्र परिश्रमं कृत्वा ज्ञानं प्राप्य दैनन्दिक आधुनिकविषयान् संस्कृतेन वर्णयन्ति तर्हि निश्चयेन संस्कृतभाषा साहित्यम् इदमित्थतया अवगन्तुं शक्नुवन्ति इति महोदयस्य अपि आशयः वर्तते बहून् विषयान् उक्तवान् आसीत् एकः न संस्कृतभाषा आचार्यः वर्तते मूलरूपेण बहून् तत्र हिन्दुसमाजस्य हिन्दुबालानां कुमाराणां एवमेव तरुणानां प्रौढजनानां च नायकानां च ये हैन्दववादं स्वीकृत्य सर्वे अग्रे गच्छन्तः सन्ति तेषां सर्वेषामपि उन्नतिः कथं भवति हिन्दू सनातनधर्मस्य सङ्ग्रहः मया रचितः चतुर्षु भाषासु महोदयेन रचितानि सर्वाणि पुस्तकानि अस्माभिः अनिवार्यरूपेण पठनीयानि बहून् आधुनिकविषयान् एवं प्राचीनविषयान् वयं नूतनविषयान् च अवगन्तुं शक्नुमः तत्र अधिकाः उत्तमसन्देशाः वर्तन्ते आदेशाः सन्ति उपदेशाः सन्ति उत्तमानि तत्र दिव्यानि नित्यजीवने उपयुक्तानि मार्गदर्शनानि च तस्मिन् पुस्तके वर्तन्ते तानि सर्वाणि वयम् अधीत्य वयं प्रचारयामः जनं प्रति गृहं प्रति नवजातशिशुः अपि अस्माकं संस्कृतिं सम्यक्तया जानीयात् इति महोदयस्य बहूनां पण्डितानां तत्र आशयः वर्तते महोदयः तु पूर्णरूपेण पूर्णमनसा च तत्र वर्तते खलु एकः श्लोकः वर्तते चक्षुषा मनसा वाचा कर्मणा च चतुर्विधं प्रसादेति लोकं यस्तं लोको अनुप्रसीदति
वयं यदि लोकम् प्रसादयामः सः लोकः अपि अस्मान् अनुप्रसादति अस्मान् अनुसरति अस्माकं एतादृशरूपेण अग्रे गच्छामः अस्माकं सौभाग्यवशात् अस्माकं SSV न्यूस् चैनल् अत्र आगतवान् अस्ति बहून् विषयान् एवमेव निवेदितवान् आसीत् पुनरेकवारं वयं संस्कृतपाठं स्वीकृत्य महोदयस्य मुखात् वयं संस्कृतपाठान् अपि संस्कृतविषयान् अपि ज्ञातुं यथाशक्ति प्रयत्नं करिष्यामश्च इति उक्त्वा अहम् अत्रैव कार्यक्रमं स्थगयामि। धन्यवादः।